ಸಿದ್ಧೇಭ್ಯ ಓಂ ನಮಃ ಸಿದ್ಧೇಭ್ಯ ಓಂ ನಮಃ ಸಿದ್ಧೇಭ್ಯ ಸಿದ್ಧೇವ್ಯ ಅನಂತಾನ ಸಿದ್ಧ ಪರಮೇಶ್ವರಿ ಭಗವಾನ್ ಕಿ ಜೈ ಸಿದ್ಧ ಭಕ್ತಿಯನ್ನು ಓದೋದನ್ನು ಹೇಗೆ ಓದಬೇಕು ಅಂತ ಕೇಳಿದ್ರು ಅದಕ್ಕೋಸ್ಕರ ಈ ವಿಡಿಯೋ ಮಾಡ್ತಾ ಇದ್ದೀನಿ ಎಲ್ಲರಿಗೂ ಜೈ ಜೀವನ ಸಿದ್ಧಾನ್ದೂತ ಕರ್ಮ ಪ್ರಕೃತಿ ಸಮುದಯಾನ್ साधितात्मस्वभावान् वन्दे सिद्धिप्रसिद्ध्यै तदनुपमगुणप्रग्रहाकृष्टितुष्टः सिद्धिः स्वात्मोपलब्धिः प्रगुणगुणगणोच्चारिदोषोपहारात् योग्योपादानयुक्त्या दृषद इह यथा हेमभावोपलब्धिः सिद्धानुद्दूतकर्मप्रकृतिसमुदयान् साधितात्मस्वभावान् वन्दे सिद्धिप्रसिद्धै तदनुपमगुणप्रग्रहाकृष्टितुष्टः सिद्धिः स्वात्मोपलब्धिः दोषोपहाराद् योग्योपादानयुक्त्या दृशदैहयता हेमभावोपलब्धिः न भावस्सिद्धिरिष्टा न निजगुण हतिस्तत्तपोभिर्नयुक्तेः अस्त्यात्मानादिबद्धः स्वकृतज फलबुक् तत्क्षयान् मोक्षभागी न भावः सिद्धिरिष्टा न निजगुण हतिस्तपोभिर्नयुक्तेः अस्त्यात्मानादिबद्धः स्वकृतज फलबुक् तत्क्षयान् मोक्षभागी ಜ್ಞಾ ಸ್ವೇಹ ಪ್ರಮತಿಸಾರಸ್ತರಧರ್ಮ ದ್ರವ್ಯೋತ್ಪತ್ತಿ ಸ್ವಗುಣಯುತಯತ ನಾಣ್ಯತ ಸಾಧ್ಯಸಿ ಜ್ಞಾತೃಷ್ಟೇಹ ಪ್ರತಿಪಸಾರ ವಿರಧರ್ಮ ದ್ರವ್ಯೋತ್ಪತ್ವ್ಯಮ ಸ್ವಗುಣಗುಣಯುತ ನಾಣ್ಯತ ಸಾಧ್ಯಸಿ मुर्निश्लोक स पन्तबाह्यहेतु प्रभवविमलसद्दर्शनज्ञानचर्या प्रघात क्षत दुरिततया व्यञ्जिताचिन्त्यसारैः प्रवरसुक महावीर्य सम्यक्त्वलब्धि ज्योतिर्वातायनादि स्थिरपरमगुणैर् तद्भुतैर्भासमानः भासमानः दर्शनज्ञानचर्या सम्पद्येतिप्रघातक्षतदुरिततया व्यञ्जिता चिन्त्यसारणैः कैवल्यज्ञानदृष्टिप्रवरसुखमहावीर्य सम्यक्त्वलब्धी ज्योतिर्वाताय जानन् पश्यन् समस्तं सममनुपरतं सम्प्रतुप्यन् वितन्वन् धुन्वन् ध्वान्तं नितान्तं निचितमनुसमं नीशभावं। कुर्वन् सर्वप्रजानाम ज्योतिरात्मा प्रजाना नमात्मा आत्मन्येव आत्मनासौ क्षणमुपजनयन् स्वात् सत् त्वं स्वयम्भूः प्रवृत्तः सत् स्वयंभूः प्रवृत्तः जानन् पश्यन् समस्तं सममनुपरितं सम्प्रतुप्यन्मितन्मन् द्वन्वन्द्वान्तं नितान्तं निचितमनु प्रीणयन् प्रीणयन्निशभावं कुर्वन् सर्वप्रजानामपरामविभवन् ज्योतिरात्मा नमात्मा आत्मन्येव नात्मना सूक्ष्ममुपजनयन् स्वन् सत्स्वं भूः प्रवृत्तः सत् स्वयं भूः प्रवृत्तः छिन्दन् mm -hmm. शेषान्न शेषान् निगलबलकलींस्तैरनन्तस्वभावैः सूक्ष्मत्वाग्र्याः वागाः गुरुलभुकगुणैः क्षायिकैः शोभमानः अन्यैश्चान्यव्यपोः प्रवणविषयसम्प्राप्तिलब्धिप्रभावै ऊर्ध्वं प्रज्या स्वभावात् समयमुपगतो धाम्नि संतिष्ठत्यग्रे छिन्दन् शेषान्न शेषान् निगलबलाकलीन् स्तैरनन्तस्वभावैः सूक्ष्मत्वाग्रावाहगाः गुरुलघुकगुणैः शायिकैः शोभमानः अन्यैश्चान्यव्यपोः प्रवणविषयसम्प्राप्तिलब्धिप्रभावै रूर्ध्वं रज्यास्वभावात् समयमुपगतो धाम्नि सन्तिष्टतीग्रे छिन्दन् शेषान्न शेषान्निगलबलकलिंस्तैलन्तस्वभावैः सूक्ष्मत्यावग्राहगाः गुरुलघुकगुणैः शायिकैः शोभमानः अन्यैष्टान्यदपोः प्रवणविषयसम्प्राप्तिलब्धिप्रभावै रूर्ध्वं व्रज्या स्वभावात् समयमुपगतो धामि हेतुर् न च भवति परो येन तेनाल्पहीनः प्रागात्मोपात्तदेहा रुचिराकार एव ह्यमूर्तः क्षुत्तृष्णाश्वासकासज्वरमरणजरानिष्टयोगप्रमोह व्यापत्यादुग्रदुःख प्रभव भवहतेः कोऽस्य सौख्यस्य माता अन्याकारातिहेतुर्न च भवति परो येन तेनाल्पहीनः रागात्मोपार्थदेहप्रतिकृतिरुचिराकार एव हि मूर्तः क्षुतृष्णाश्वासकासज्वरमरणाज्वरानिष्टयोगप्रमोहा व्यापत्या दुग्रदुःखप्रभव भवहतेः कोऽस्य सौख्यस्य माता आत्मोपादाना सिद्धं स्वयमतिशया वद्वति वद्वीतबाधं विशालम् रुद्धिह्रासव्यपीतं विषयविरहितं निप्रतिद्वन्द्वभावम् अन्यद्रव्यानपेक्षं निरुपमममितं शाश्वतं सर्वकालम् उत्कृष्टानन्तसारं परमसुखमतस्तस्य सिद्धस्य जातम् आत्मोपादानसिद्धं स्वयमतिशयवद्विक्तवादं विशालं रुद्दिघ्रासव्यपेतं निषयविरहितं निप्रतिद्वन्द्वभावम् अन्यद्रव्यानपेक्षं निरुपमममितं शाश्वतं सर्वकालम् उत्कृष्टानन्तसारं परमसुखमतस्तस्य सिद्धस्य जातं न नार्तः क्षुत्रोद्विनाशाद् विविधरसयुतैरनन् रन्नपानैरशुच्या विविधरसयुतैर् रन्नपानैरशुच्य न स्पृष्टेर्गण्डमालैर्न हि मृदुशयनैर्ग्लानिद्रादभावात् आतङ्कातेरभावे तदुपशमनसद्देशजानस्तवद् दीपा नर्तक्य वद्ध्वा व्यपगततिमिरे दृश्यमाने समस्ते नास्तः क्षुतृग्विनाशाड् विविधरसयुतैरन्नपानैरशुच्या न स्पृष्टैर्गन्धमालैर्न हि मृदुशयनैर्ग्लानि निद्राद्यभावात् आतङ् आतङ्कार्तेरभावे तदुपशमनसद्वेषजा नर्तात् तावद् नर्ता तावद् दीपानर्तक्य वद्वा तिमिरे दृश्यमाने समस्ते नातः क्षुत्रग्विनाशात् विविधरसयुतैरन्नपानैरशुच्या न स्पृष्टैर्गन्धमालैर्न हि मृदुशयनैर्ग्लानि निद्रादभावाद् अन् आतङ्कातेरभावे तदुपशमनसद् ता ब दीपानर्तक्यवद्वा व्यपगततिमिरे दृश्यमाने समस्ते नातः क्षुत्रुर्विनाशाड्विविधरचयितैरन्नपानैर्शुच्या न ना स्पृष्टैर्गन्धमालैर्न हिन्दु शयनैर्ग्लानि निद्रादभावात् आतङ्कार्तेरभावे तदुपशमनसद्वेषजान्नवद् दीपानर्तक्यवद्वा व्यपगततिमिरे दृश्यमाने समस्ते तादृक् नय सम्पत्समेता चर्या सिद्धाः समन्तात् देवादि विश्वदेवादिदेवाः भूता भव्या भवन्तः सकलजगति ये स्तूयमाना तान् सर्वान् नौ निजिग निजिगमिशिरुरम् तत्स्वरूपं त्रिसन्ध्यं तादृक्सम्पः समेता विविदनयतपः संयमज्ञानदृष्टिचर्यासिद्धाः समन्तात् प्रवित यशसो विश्वदेवादिदेवाः भूता भव्या भवन्तः सकलजगति यैस्तूयमाना विशिष्ट्यैस्तान् सर्वान्नौम्यनन्तान् निजिगम्यशं तत्स्वरूपं त्रिसन्ध्यम् कृत्वा चतुरष्ट दोषविरहितं सुपरिशुद्धम् अतिभक्तिसम्प्रयुक्तो यो वन्दते सो लघुलभते परमसुखं कृत्वा कायोस्सर्गं चतुरष्टदोषविरहितं सुपरिशुद्धम् अतिभक्तिसम्प्रयुक्तो यो वन्दते सो लघु लभते परमसुखम् कृत्वा कायोत्सर्गं चतुरष्टदोषविरहितं सुपरिशुद्धम् अतिभक्तिसम्प्रयुक्तो यो वन्दते सो लघु लभते परमसुखम् इ् इच्छामि बन्ते सिद्धभक्ति कौसगो कवो तस्सालोच्युं सम्मनानसम्मदंसनसं अट्टविह कम्मविप्पमुक्कानम् அட்டகுணசம்பனம் உட்லோயாமட்டயம்மி பைத்தியனம் தவசித்தம் நயசித்தம் சஞ்சமசித்தானம் சரித்தி அதிதான ஒட்டமன காலத்தயசித்தம் சவ்வசித்தம் நிச்சகாலம் அஞ்சீமி பூஜைமி வண்டாமி நமம்சாமி துக்கவு கம்மக்கவு போ சுகைகமனம் சமாணம்